Namaste. Welcome to Sri Lalita Sahasranama Tutorials, Episode 5. In this episode, we learn stanzas from 131 to 160. Hope you all are practicing Stotram daily with us. By repeating Stotram again and again, you will feel Raksha Kavacham around you and you will be under lot of blessings of Sri Lalita Mata. So let us begin Stotram. ॐ श्रीललितादेव्यै नमः। अष्टमूर्तिरजा जैत्री अष्टमूर्तिरजा जैत्री लोकयात्राविधायिनी लोकयात्राविधायिनी एकाकिनी भूमरूपा एकाकिनी भूमरूपा निर्द्वैताद्वैतवर्जिता निर्द्वैताद्वैतवर्जिता अन्नदा वसुधा वृद्धा अन्नदा वसुधा वृद्धा ब्रह्मात्मैक्यस्वरूपिणी ब्रह्मात्मैक्यस्वरूपिणी बृहती ब्राह्मणी ब्राह्मी बृहती ब्राह्मणी ब्राह्मी ब्रह्मानन्दा बलिप्रिया ब्रह्मानन्दा बलिप्रिया भाषारूपा बृहत्सेना भाषारूपा बृहत्सेना भावा भावविवर्जिता भावा भावविवर्जिता सुखाराध्या शुभकरी सुखाराध्या शुभकरी शोभना सुलभा गतिः शोभना सुलभा गतिः राजराजेश्वरी राज्य राजराजेश्वरी राज्य दायिनी राज्यवल्लभा दायिनी राज्यवल्लभा राजराजेश्वरी राज्यदायिनी राज्यवल्लभा राजराजेश्वरी राज्यदायिनी राज्यवल्लभा राजत्कृपा राजपीठ राजत्कृपा राजपीठ निवेशितनिजाश्रिता निजाश्रिता निजाश्रिता राज्यलक्ष्मी कोशनाथा राज्यलक्ष्मी कोशनाथा चतुरङ्गबलेश्वरी चतुरङ्गबलेश्वरी साम्राज्यदायिनी साम्राज्यदायिनी सत्यसन्धा सत्यसन्धा सागरमेखला सागरमेखला दीक्षिता दैत्यशमनी दीक्षिता दैत्यशमनी सर्वलोकवशङ्करी सर्वलोकवशङ्करी सर्वार्थदात्री सावित्री सर्वार्थदात्री सावित्री सर्वार्थदात्री सावित्री सच्चिदानन्दरूपिणी सच्चिदानन्दरूपिणी देशकला परिच्छिन्ना देशकला परिच्छिन्ना सर्वगा सर्वमोहिनी सर्वगा सर्वमोहिनी सरस्वती शास्त्रमयी सरस्वती शास्त्रमयी गुहाम्बा गुह्यरूपिणी गुहाम्बा गुह्यरूपिणी सर्वोपाधिविनिर्मुक्ता सर्वोपाधिविनिर्मुक्ता सदाशिवपतिव्रता सदाशिवपतिव्रता सम्प्रदायेश्वरी साध्वी सम्प्रदायेश्वरी साध्वी गुरुमण्डलरूपिणी गुरुमण्डलरूपिणी कुलोत्तीर्णा भगाराध्या। कुलोत्तीर्णा। नाभगाराध्या। माया मधुमती मही। माया मधुमती मही। गणाम्बा गुह्यकाराध्या। गणाम्बा गुह्यकाराध्या। कोमलाङ्गी गुरुप्रिया। कोमलाङ्गी गुरुप्रिया। स्वतन्त्रा सर्वतन्त्रेशी। स्वतन्त्रा सर्वतन्त्रेशी। दक्षिणामूर्तिरूपिणी। दक्षिणामूर्तिरूपिणी। सनकादि समाराध्या। सनकादि समाराध्या। शिवज्ञानप्रदायिनी। शिवज्ञानप्रदायिनी। चित्कलानन्दकलिका। चित्कलानन्दकलिका। प्रेमरूपा प्रियङ्करी। प्रेमरूपा प्रियङ्करी। नामपारायणप्रीता। नामपारायणप्रीता। नन्दिविद्यानटेश्वरी। नन्दिविद्यानटेश्वरी। मिथ्या जगदिधिष्ठाना। मिथ्या जगदिधिष्ठाना। मुक्तिदा मुक्तिरूपिणी। मुक्तिदा मुक्तिरूपिणी। लास्यप्रिया लयकरी लज्जा। लास्यप्रिया लयकरी लज्जा। रम्भादिवन्दिता। रम्भादिवन्दिता। भवधा वसुधा वृष्टिः। भवदा वसुधा वृष्टिः। पापारण्यदावानला। पापारण्यदावानला। दौर्भाग्यतूलवातूला। दौर्भाग्यतूलवातूला। जराध्वन्तरविप्रभा। जराध्वन्तरविप्रभा। भाग्याब्धि चन्द्रिका। भाग्याब्धि चन्द्रिका। भक्तचित्तेति घनाघना। भक्तचित्तेति घनाघना। रोगपर्वत। रोगपर्वत। दम्भोलिर्मृत्युदारु। दम्भोलिर्मृत्युदारु। कुठारिका। कुठारिका। महेश्वरी महाकाली। महेश्वरी महाकाली। महाग्रासा महाशना। महाग्रासा महाशना। अपर्णा चण्डिका। अपर्णा चण्डिका। चण्डमुण्डासुर। चण्डमुण्डासुर। निषूदिनी। निषूदिनी। क्षराक्षरात्मिका। क्षराक्षरात्मिका। सर्वलोकेशी विश्वधारिणी। सर्वलोकेशी विश्वधारिणी। त्रिवर्गधात्री सुभगा। त्रिवर्गदात्री सुभगा। त्र्यम्बका त्रिगुणात्मिका। त्र्यम्बका त्रिगुणात्मिका। स्ववर्गा सवर्गदा शुद्धा। स्ववर्गा सवर्गदा शुद्धा। जपा पुष्पनिभाकृतिः। जपा पुष्पनिभाकृतिः। ओजोवती द्युतिधरा। ओजोवती द्युतिधरा। यज्ञरूपा प्रियव्रता। यज्ञरूपा प्रियव्रता। दुराराध्या दुरादर्शा। दुराराध्या दुरादर्शा। पाटली कुसुमप्रिया। पाटली कुसुमप्रिया। महती मेरुनिलया। महती मेरुनिलया। मन्दारकुसुमप्रिया। मन्दारकुसुमप्रिया। वीराराध्या विराड्रूपा। वीराराध्या विराड्रूपा। विरजा विश्वतोमुखी। विरजा विश्वतोमुखी। प्रत्यग्रूपा पराकाशा। प्रत्यग्रूपा पराकाशा। प्राणदा प्राणरूपिणी। प्राणदा प्राणरूपिणी। मार्ताण्डभैरवाराध्या। मार्ताण्डभैरवाराध्या। मन्त्रिणीन्यस्तराज्यदुः। मन्त्रिणीन्यस्तराज्यदुः। त्रिपुरेति जयत्सेना। त्रिपुरेति जयत्सेना। निस्त्रैगुण्या परापरा। निस्त्रैगुण्या परापरा। सत्यज्ञानानन्दरूपा। सत्यज्ञानानन्दरूपा। सामरस्य परायणा। सामरस्य परायणा। कवर्दिनी कलामाला। कवर्दिनी कलामा। कपर्दिनी कलामाला। कपर्दिनी कलामाला। कामधुक् कामरूपिणी। कामधुक् कामरूपिणी। कलानिधिः काव्यकला। कलानिधिः काव्यकला। रसज्ञा रसशेवधिः। रसज्ञा रसशेवधिः। पुष्पा पुरातना पूज्या। पुष्पा पुरातना पूज्या। पुष्करा पुष्करेक्षणा। पुष्करा पुष्करेक्षणा। परं ज्योतिः परं धाम। परं ज्योतिः परं धाम। परमाणुः परात्परा। परमाणुः परात्मरा। पाशहस्ता पाशहन्त्री। पाशहस्ता पाशहन्त्री। परमन्त्रविभेदिनी। परमन्त्रविभेदिनी। मूर्ता मूर्ता नित्यतृप्ता। मूर्ता मूर्ता नित्यतृप्ता। मुनिमानसहंसिका। मुनिमानसहंसिका। सत्यव्रता सत्यरूपा। सत्यव्रता सत्यरूपा। सर्वान्तर्यामिनी सती। सर्वान्तर्यामिनी सती। ब्रह्माणि ब्रह्मजननी। ब्रह्माणि ब्रह्मजननी। बहुरूपा बुधार्चिता। बहुरूपा बुधार्चिता। प्रसवित्री प्रसवित्री। प्रसवित्री। प्रञ्चडाज्ञा। प्रञ्चडाज्ञा। प्रतिष्ठा प्रकटाकृतिः। प्रतिष्ठा प्रकटाकृतिः। प्राणेश्वरी प्राणदात्री। प्राणेश्वरी प्राणदात्री। पञ्चाशत्पीठरूपिणी। पञ्चाशत्पीठरूपिणी। विशृङ्खला विविक्तस्था। विशृङ्खला विविक्तस्था। वीरमाता वियस्प्रतुः। वीरमाता वियस्प्रतुः। मुकुन्दा मुक्तिनिलया। मुकुन्दा मुक्तिनिलया। मूलविग्रहरूपिणी। मूलविग्रहरूपिणी। भावज्ञा भवरोगघ्नी। भावज्ञा भवरोगघ्नी। भवचक्रप्रवर्तिनी। भवचक्रप्रवर्तिनी। छन्दस्सारा शास्त्रसारा। छन्दस्सारा शास्त्रसारा। मन्त्रसारा तलोदरी। मन्त्रसारा तलोदरी। उदारकीर्तिरुद्धाम वैभवा। उदारकीर्तिरुद्धाम। उदारकीर्तिरुद्धाम। वैभवा वर्णरूपिणी। वैभवा वर्णरूपिणी। जन्म मृत्युजरा तप्त। जन्म मृत्युजरा तप्त। जनविश्रान्तिदायिनी। जनविश्रान्तिदायिनी। सर्वोपनिषदुद्घुष्टा। सर्वोपनिषदुद्घुष्टा। शान्त्यतीतकलात्मिका। शान्त्यतीतकलात्मिका। गम्भीरा गगनान्तस्था। गम्भीरा गगनान्तस्था। गर्विता गानलोलुपा। गर्विता गानलोलुपा। कल्पनारहितकाष्ठाकान्ता। कल्पनारहिता। कल्पनारहिता। काष्ठा कान्ता। काष्ठा कान्ता। कान्तार्धविग्रहा। कान्तार्धविग्रहा। ॐ श्री ललितादेव्यै नमः। ॐ श्री ललितादेव्यै नमः। Today we learned Sri Lalita Sahasranama Stotram stanzas from 131 to 160. We are trying to teach Stotram as easier as possible for you. Kindly share this link as many as possible so that everyone can get the benefit of easiest way of learning Sri Lalita Sahasranama Stotram. Hope you all give likes for our effort and subscribe our channel, and don't forget to press the bell icon. See you next episode. Namaskar.